दृष्टान्तश्च साधनविकलः इति ग्रन्थः। दृष्टान्ते प्रदीपप्रभायाम् अप्रकाशकार्थप्रकाशकत्वम् नास्ति, प्रकाशकत्वम् ज्ञानस्यैव धर्मः। प्रभा तावत् प्रकाशिका न भवति, इन्द्रियाणि ज्ञानम् उत्पादयन्ति, तत्र प्रभायाः सहकारित्वम् वर्तते तमो न्यसनद्वारा। दीपस्य प्रकाशकत्वव्यवहारः वर्तते, किल सव्यवहारः कथम् इति चेत्, प्रकाशोत्पत्तौ व्याप्रियमाण इन्द्रियाणाम् उपकारकत्वम् अपेक्ष्य तत्र प्रकाशकत्वव्यवहारः। यदि ज्ञानतुल्यप्रकाशकत्वम् अस्माभिः दीपप्रभायाम् नोच्यते, उभयसाधारणम् किञ्चित् प्रकाशकत्वम् वर्तते, तत् प्रकाशकत्वम् किं रूपम् इति चेत् विषयावरणनिरसनरूपम्। तदाश्रित्य अप्रकाशितार्थप्रकाशकत्वम् दृष्टान्ते वर्तते इति ब्रूमः इत्यपि वक्तुम् न शक्यते। प्रकाशकत्वम् विषयावरणभङ्गमात्रम् न, किन्तु अर्थपरिच्छेदसहितम् तत् अर्थपरिच्छेदो नाम व्यवहारयोग्यतापादनम्। यदि उपकारकत्वमात्रम् अभिप्रेत्य प्रभायाः दृष्टान्तत्वम् सङ्गच्छते इति वदति भवान्, तदा उपकारकतमत्वम् इन्द्रियाणाम् अस्ति इति, तत्रापि प्रकाशकत्वम् अस्ति इति, तत्र सनिवर्तिवस्तन्त्रपूर्वकत्वम् नास्ति इति व्यभिचारः भवति हेतोः इति स्थितिः। इतः परम् प्रतिप्रयोगाश्च विवादाध्यासकमज्ञानम् न ज्ञानमात्रब्रह्माश्रयम् अज्ञानत्वात् शक्तिकादि अज्ञानवत् ज्ञात्राश्रयम् हि तत् इति ग्रन्थः। अत्र त्रयः प्रतितर्काः आदौ उच्यन्ते। अज्ञानम् पक्षीकृत्य ये ते तर्काः प्रवर्तन्ते। प्रथमतर्के शुक्तिकाद्यज्ञानम् दृष्टान्तः। शुक्तिकाद्यज्ञानम् ज्ञानसमानाधिकरणम्, परन्तु भवदीयम् अज्ञानम् ज्ञानमात्रब्रह्माश्रयम् इत्युच्यते, तद् भवितुम् नार्हति। ज्ञानमात्रब्रह्माश्रितत्वम् कथम् अज्ञानस्य भवति नाम, ज्ञानाश्रितत्वम् कथम् भवति, ज्ञानाश्रयाश्रितत्वम् हि भवति इति प्रतितर्कस्य अभिप्रायः। तेन किम् स्वदेशगतत्वांशः निरस्तः अनुमान्य, स्वदेशगतत्वम् इत्युक्तम् किम्? स्वदेशगतत्वम् नाम स्वं ज्ञानम्, तद्देशः स्वयमेव ब्रह्मविषये, ब्रह्मज्ञानस्य देशः ब्रह्मैव, ब्रह्मात्मकज्ञानस्य देशः ब्रह्मैव स्वप्रकाशत्वात्, अदेव स्वाश्रये कृत्वा स्वदेशे सपक्षः सा अंशः खण्डितः। द्वितीयम् प्रतितर्कम् आह विवादाध्यासितम् अज्ञानम् न ज्ञानमात्रम् ब्रह्मावरणम् अज्ञानत्वात् शुक्तिकादि अज्ञानवत् इति। अत्र किम् उच्यते चेत्, विवादपदम् अज्ञानम् न ज्ञानमात्रम् ब्रह्मावरणम्, ज्ञानमात्रब्रह्मावरणम् न इत्यनेन स्वविषयावरण इत्यस्ति किल, सः अंशः निराक्रियते शुक्तिकाद्यज्ञानवत् इति। शुक्तिकाद्यज्ञानम् विषयावरणम् भवति, ज्ञानावरणम् तु न भवति इति तत्र उक्तमस्ति। तृतीयः अंशः स्वनिवर्ति इति, तम् अंशम् निराकर्तुम् आह विवादाध्यासितम् अज्ञानम् न ज्ञाननिवर्तनम्
ज्ञान निवर्त्यम ज्ञान विषय अनावरणत्वात् यद् ज्ञान निवर्त्यम अज्ञानम तद् ज्ञान विषयावरणम यथाशक्तिकादि अज्ञानम इति अस्मिन् तर्के किं उच्यते इदम् अज्ञानम ज्ञान निवर्त्यम न भवति ज्ञान विषय अनावरणत्वादि यद्यद् ज्ञान निवर्त्यम वर्तते तद् ज्ञान विषय आवरणम भवति शुक्तिकादि अज्ञानम ज्ञान निवर्त्यम भवति ज्ञानस्य विषयम् आवरणोति अस्य ज्ञान निवर्त्यत्वं वक्तुं न शक्यते कुतः ज्ञान विषय आवरणत्वाभावः अत्र वर्तते इति स्थितिः इतःपरं ब्रह्मपक्षक अनुमानत्रयम् उच्यते ब्रह्म न अज्ञान आस्पदम् ज्ञातृत्वग्रहात् घटादिवत् स्पष्टम् अज्ञान आस्पदम् नाम अज्ञान आश्रयः ब्रह्म न अज्ञानास्पदम् इत्यनेन ब्रह्मगतत्वम् अज्ञानस्य नास्ति इत्युच्यते स्वदेशगतत्वं निराक्रियते द्वितीयं ब्रह्म न अज्ञान आवरणं ज्ञान विषयत्वात् ब्रह्म न अज्ञान आवरणं नाम बहुरी समासः ब्रह्म अज्ञानावरणकं न भवति ब्रह्म अज्ञान आवरणकं न भवति उतः ज्ञान विषयत्वात् तत्र या रीतिः वर्तते सैव रीतिः अत्रापि पक्षभेदमात्रम् तत्र अज्ञानं पक्षः अत्र ब्रह्मपक्षः ज्ञातं वा ज्ञान विषयत्वात् यत् अज्ञान आवरणकम् यत् अज्ञान आवरणकम् तत् ज्ञान विषयो भवति यथा शुक्तिः यत् अज्ञान आवरणकम् तद् ज्ञान विषयः भवति यथा शुक्तिः तदेव लिखितमस्ति यत् अज्ञानावरणम् नाम अज्ञानावरणकम् तद् ज्ञान विषयभूतम् यथा शुक्तिकादि ब्रह्म न ज्ञान निवर्त्य अज्ञानम् ज्ञानाविषयत्वात् ब्रह्म तावत् ज्ञान निवर्त्य अज्ञानम् अज्ञानकम् न भवति कुतः ज्ञान विषयत्वात् यत् ज्ञान विषयः भवति यत् ज्ञान विषयः न भवति तत् ज्ञान निवर्त्य अज्ञानकम् न भवति तत्र पश्यन्तु शुक्तिका वर्तते शुक्तिका ज्ञान विषयः ज्ञान विषयः ज्ञान अविषयः यः भवति सः ज्ञान निवर्त्य अज्ञानकः न भवति अत्र व्यतिरेक अनुमानम् यद् ज्ञान निवर्त्य अज्ञानम् यद् ज्ञान निवर्त्य अज्ञानकम् शुक्तिशकलम् तद् ज्ञान विषयः दृष्टः तद् ज्ञान विषयः दृष्टः अनेन निवर्त्यत्वांश निराकरणं क्रियते पूर्वदेव अत्रापि प्रथमतः स्वदेशगतत्वांशः निराकृतः अनन्तरं सावरण स्वविषयावरणत्वांशः निराकृतः अनन्तरं स्वनिवर्त्यत्वांशः निराकृतः इतःपरं विवादाध्यासकं प्रमाणज्ञानम् इत्यनेन प्रागभावव्यतिरिक्तत्वम् इति कश्चित् अंशः उक्तः किल सोंशः अत्र निराक्रियते विवादाध्यासकं प्रमाणज्ञानं स्वप्रागभाव अतिरिक्त अज्ञानपूर्वकम् इति शिशाधीशुः पूर्वपक्षी विवादाध्यासकं प्रमाणज्ञानम् स्वप्रागभावातिरिक्त अज्ञानपूर्वकम् इति साधयितुम् इच्छति पूर्वपक्षी एतैस्तु उच्यते विवादाध्यासकम् प्रमाणज्ञानम् इत्यनेन स्वप्रागभावव्यतिरिक्तत्वांशनिराकरणं क्रियते कथम् स्वप्रागभावव्यतिरिक्त अज्ञानपूर्वकम् इति भवान् साधयितुम् इच्छति स्वप्रागभावव्यतिरिक्त अज्ञानपूर्वकत्वं नास्ति इति मया उच्यते तथा प्रमाणज्ञानत्वात् कथम् चेत् दृष्टान्तः भवदभिमत अज्ञानसाधन प्रमाणज्ञानवत् ह्यः उक्तं किल अज्ञानविषयक अनिमितिः
अज्ञानान्तरपूरिका न भवति। कुतः अज्ञानं विषयः तस्य आच्छादकम् अज्ञानम् अन्यत् स्वीक्रियते चेत् इदम् अज्ञानमेव असिज्यति। अज्ञानेन आवृतं भवति चेत् आच्छादितं भवति चेत् साक्षिचैतन्ये वाक्यं न भवति चेत् कार्यकर्तृत्वं न भवति। तर्हि तादृशस्य अज्ञानस्य कल्पनेन कोऽपि लाभः नास्ति। भवता इदं वक्तुं शक्यते अज्ञानविषयकानिमित्यनन्तरं कार्यकर्तृत्वं भवतु, ततःप्राक् तु आवृतम् आसीदम् अज्ञानम्, तदनन्तरं कार्यकर्तृत्वं भवतु इति चेत् तत् तेषां मतविरुद्धम्। अज्ञानम् अनादि इति स्वीक्रियते, ततः पूर्वं तस्य असत्त्वं स्वीकर्तव्यं स्यात्, ततः पूर्वम् आवृतम् आसीत् इत्युक्तौ मिथ्याभूतस्य पदार्थस्य साक्षिचैतन्ये भाष्यत्वं ततः पूर्वं नासीत्। तर्हि ततः पूर्वं तद् अस्ति चेत् किं प्रमाणम्? मिथ्याभूतपदार्थः आवृतः इति कथं वक्तुं शक्यते? अत एव मया सर्वदा उच्यते आवरणं कस्य भवति? प्रकाशस्य भवति, जडस्य तु न भवति। किल ज्ञानं न वस्तुना विनाशकम्, शक्तिविशेष ऊब्रह्मण विरेसति ज्ञानत्वात्। यद् वस्तुनो विनाशकं तत् शक्तिविशेष ऊब्रह्मितज्ञानम् अज्ञानञ्च दृष्टं यथा ईश्वरयोगिप्रभृतिज्ञानं यथा च मुद्रादि इति। तत्र एवमुच्यते ज्ञानं वस्तुनः विनाशकं न भवति, ज्ञानं वस्तुनः विनाशकं न भवति। कुतः इति चेत् वस्तुविनाशकत्वं ज्ञानस्य न भवति। वस्तु कथं ज्ञानेन गच्छति? मम ज्ञानं भवति इति कृत्वा अत्र पुरतः विद्यमानः घटः अपैति वा? ज्ञानं वस्तुना विनाशकं न भवति। परन्तु तत्र एवम् उक्तमस्ति शक्तिविशेष ओब्रह्म विरहे सति इति। अतः गरुडध्यानं क्रियते, गरुडध्यानं तु ज्ञानमेव, गरुडध्यानं ज्ञानमेव, तस्य तु वस्तुविनाशकत्वं भवति। गरुडध्यानेन सर्पस्य अपसरणं भवति इत्यादिकम् अस्माभिः श्रूयते किल, तर्हि वस्तुविनाशकत्वं गरुडध्यानं भवति चेत् तत्र ज्ञाने शक्तिविशेष उपबृंहितत्वं वर्तते। शक्तिविशेष उपबृंहितत्वं नास्ति चेत् ज्ञानस्य वस्तुविनाशकत्वं नास्ति। तदेव लिखितमस्ति यत् वस्तुना विनाशकं तत् शक्तिविशेष उपबृंहितज्ञानं भवेत् अथवा ज्ञानभिन्नं भवेत्। अज्ञानञ्च दृष्टं ज्ञानभिन्नं भवेत्, ज्ञानञ्च शक्तिविशेष उपबृंहितं भवेत् यथा ईश्वरयोगिप्रभृतिज्ञानं, यथा च मुद्रादि, मुद्रादिकम् अज्ञानं भवति ज्ञानभिन्नं भवति। अत्र अज्ञानशब्दस्य ज्ञानभिन्नम् इति अर्थः। इतः परम् भावरूपम् अज्ञानं न ज्ञानविनाश्यं भावरूपत्वात् घटपति जन्म। भवता इदम् अज्ञानम् उच्यते किल भावरूपम् इति, भावरूपत्वादेव घटादिवत् ज्ञानविनाश्यं न भवति इति प्रतितर्कः उच्यते, प्रतितर्कः उच्यते। सः वदति अथोच्येत इत्यनेन बाधकज्ञानेन पूर्वज्ञानोत्पन्नानां भयादिः नश्यति किल तद्वत्। नाम भावरूपम् अज्ञानं ज्ञानविनाश्यं न भवति। कुतः भावरूपत्वात्? भावरूपत्वेपि भयं ज्ञानेन बाधकज्ञानेन निवर्त्यते किल, तर्हि भावरूपत्वा ज्ञानविनाश्यत्वा भावः इति कथं वक्तुं शक्यते इति पूर्वपक्षः ज्ञातवा। तत्र समाधानं वदति भयादीनां ज्ञानेन विनाशः नास्ति, भयादीनां ज्ञानेन विनाशः नास्ति, भयं तावत् क्षणिकत्वात् स्वयमेव अपैति। उत्तरोत्तरभयं न जायते बाधकज्ञानसन्निधानात् तावदेव। बाधकज्ञानं भयनिवर्तकं न, तदेव नहि ज्ञानेन तेषां विनाशः, क्षणिकत्वेन तेषां स्वयमेव विनाशः।
कारण निवृत्त्या च पश्चादनुत्पत्ते क्षणिकत्वं च तेषां ज्ञानवद् उत्पत्ति कारण संविधान एव उपलब्धे क्षणिकत्वं कथम ज्ञानवत् उत्पत्ति कारण संविधान एव उपलब्धे उत्पत्ति कारण संविधान एव भयादिकम् उपलभ्यते उत्पत्ति कारण नाम अतः सर्वः वर्तते सर्वस्य ज्ञानम् उत्पद्यते ज्ञानं तावत् भयोत्पत्ति कारणं तत्सन्निधाने तद् भयोत्पत्ति कारणभूत ज्ञानं यदा अस्ति तदानीमेव भयं जायते अयं सर्पः इति ज्ञानं यदा अपयति ततः परं तु भयं न भवति अन्यथा अनुपलब्धेश्च तत् कारणं यदा न भवति कारणसन्निधाने सति उपलभ्यते भयम् कारणसन्निधानाभावे भयं तु नोपलभ्यते कारणसन्निधान अनुवृत्ति कारणसन्निधानाभाव अनुवृत्तिश्च अनुवृत्ति वर्तेत कारणसन्निधान तन्निवृत्ति अनुविधायि सद्भाव अनुद्भावौ क्षणिकत्वम् आपादयितः कृतप्रकाशिकायाम् उक्तम् यदि भयादीनां क्षणिकत्वं नास्ति इत्युच्यते तदानीं किं भवति एकं भयं तत् स्थायि तद् ज्ञानं वर्तते इति कृत्वा भयान्तरं जायते तज्ज्ञानं पुनः वर्तते पुनः भयान्तरं जायते इति युगपद् अनेकभयानाम् उपलब्धस्य भयादिहेतु ज्ञानसम्पतौ सत्याम् अविशेषेण सर्वेषां ज्ञानानां भयादि उत्पत्ति हेतुत्वेन इदं ज्ञानमेव भयोत्पत्ति हेतुः अन्यत् ज्ञानं भयोत्पत्ति हेतुः न इति वक्तुं न शक्यते इदानीम् अनेकभयोपलब्धिप्रसङ्गः अत्र अज्ञानं भावरूपम् अत एव न ज्ञानविनाश्यम् इति सिद्ध्यर्थमेव पूर्वं वस्तु न ज्ञानविनाश्यम् ज्ञानं न वस्तुविनाशकम् इति ज्ञानं वस्तुविनाशकं न भवति तदनन्तरम् अन्योपि हेतुः अन्योपि हेतुः उच्यते भावरूपम् अज्ञानं भावत्वादेव ज्ञानविनाशं न भवति तदुपरि मध्ये प्रश्नः जातः ज्ञानविनाशं न भवति इति भवता कथम् उच्यते भयं वस्तुरूपमेव किल तद् ज्ञानविनाशं दृष्टं किल इति प्रश्नः तत्र मध्ये किञ्चित् विचारः कृतः स्वप्रागभावव्यतिरिक्त वस्तुन्तरपूर्वकम् इत्युक्तम् तत्र उच्यते स्वप्रागभावव्यतिरिक्त वस्तुन्तरपूर्वकमिति व्यर्थविशेषण उपादानेन प्रयोगकुशलता अच्च आविष्कृता इति किमत्र व्यर्थ वैयर्थ्यं स्वप्रागभावव्यतिरिक्त इति वक्तव्यमेव अन्यथा सिद्धसाधनं भवति अभावादाय सिद्धसाधनं भवति ज्ञाननिवर्त्यः अभावः स्वीक्रियेत सिद्धसाधनं भवति अतः सुप्रागभावव्यतिरिक्ते इति आवश्यकमेव तर्हि प्रयोगकुशलता च आविष्कृता भवति इति भाष्यकारः कथं तत्र परिहसति चेत् प्राक् इति शब्दः नापेक्षितः अभाव इत्युक्तावे अलं स्वप्रागभाव इत्यपि नापेक्षितम् स्वप्रागभाव इत्यपि नापेक्षितम् अभावव्यतिरिक्त स्वविषयावरण स्वनिवर्त्य स्वदेशगत वस्तुपूर्वकम् स्वदेशगत वस्तुपूर्वकमित्येव उच्यतां तद्वस्तु अवश्यं स्वापेक्षया भिन्नमेव भविष्यति प्रमाणज्ञानम् इदानीमेव जातम् स्वस्य स्वपूर्वकत्वं तु न भवति किल अतः वस्त्वन्तर इत्यत्र अन्तरशब्दः व्यर्थः स्वप्रागभावव्यतिरिक्त वस्तुन्तरपूर्वकमिति व्यर्थविशेषण उपादानेन प्रयोगकुशलता च आविष्कृता अतः अनुमानेनापि न भावरूपाज्ञानसिद्धिः अनुमानेनापि भावरूपाज्ञानसिद्धिः नास्ति श्रुत्या भावरूपाज्ञानं सिद्ध्यति पूर्वं काश्चित् श्रुतयः उक्ताः
नासदासी नो सदासी अनुदेन प्रत्युढ़ाः इत्यादि तत्र अज्ञान साधनम् परन्तु पूर्वं मिथ्यात्व विषये श्रुतयः उक्ताः अविद्याया विषये श्रुतयः उक्ताः परन्तु अविद्या सदृश निर्वचनीया इति श्रुतिः नोपात्ता नोपात्ता नासदासी नोसदासीत् इत्याद्या श्रुतयः तत्र श्रुति श्रुत्या भावरूप अज्ञानं सिद्ध्यति अर्थापत्या भावरूप अज्ञानं सिद्ध्यति सच्चेत् न बाध्येत असच्चेत् न प्रतीयेत इति अर्थापत्या भावरूप अज्ञानं सिद्ध्यति इति वादस्तु अग्रे निरसिष्यते इत्युक्तम् अनन्तरमेव उच्यते भावरूप अज्ञानं स्वीकर्तव्यम् लोके पदार्था सर्वे मिथ्याभूता मिथ्याभूतस्य पदार्थस्य उपादानमपि मिथ्यैव भवति अतः मिथ्याभूतानां पदार्थानां मूलतया उपादानतया मिथ्याभूतं किञ्चित् वक्तव्यं तद् अज्ञानमेव तच्च अज्ञानम् अत्वदिष्टमेव भवितुमर्हति मिथ्याभूतम् अज्ञानमिति भवता वेदान्तिना स्वीक्रियते चेत् तस्य सदसद अनिर्वचनीयत्वम् अत्वद्रीत्या वक्तव्यमेव भवति इत्यस्य अभिप्रायः तदपि न युक्तम् न विलक्षणत्वादिति अधिकरणन्यायेन परिह्रियते न विलक्षणत्वादस्य तथात्मशब्दादिति सूत्रम् तत्र महत् अधिकरणम् तस्मिन् अधिकरणे विलक्षणयोरपि कार्यकारणभावः भवितुमर्हति इति उक्तम् अतः मिथ्याभूतस्य उपादानं मिथ्यैव भवितुमर्हति इति निर्बन्धः वक्तुं न शक्यते अतः अनिर्वचनीय अज्ञानविषया न काचिदपि प्रतीतिरस्ति अनिर्वचनीय अज्ञानविषया प्रतीतिः प्रत्यक्षात्मिका वा अनुमानात्मिका वा शब्दबोधात्मिका वा कापि नास्ति अर्थापत्तिरूपा वा बाधैरपि न तथा अभ्युपगमनीयम् इयं पङ्क्तिरस्ति किल एतदारभ्य कश्चित् महान् विषयः वर्तते प्रतीतिः भ्रान्तिः बाधः इति अंशत्रयम् उक्तम् प्रतीतिस्तावत् द्विविधा भ्रान्तिः अभ्रान्तिश्च इति तत्र भ्रान्तिः नाम अन्यथा व्यवहारस्य हेतुभूताधीः बाधो नाम आरोपिताकार विरुद्धाकारविषयिणी बुद्धिः स च आकारः रजतभेदः इति स्यात् शुक्तित्वम् इति स्यात् प्रतीतिः भ्रान्तिः बाधश्च एतैः किं लभ्यते सहस अनुवचनीय पदार्थः नास्ति इति लभ्यते न तथा सदस अनुवचनीयत्वम् अभ्युपगमनीयम् नाभ्युपगमनीयम् एतेव इदमेव मुख्यम् अस्ति अस्मिन् प्रकरणे विपरीतप्रकरणे तत्र उच्यते प्रतीयमानमेव हि प्रतीतिभ्रान्तिबाधविषयः पश्यतु शुक्तौ रजतमिति बुद्धिः किं प्रतीयते तत्र रजतं प्रतीयते प्रतीयमानं नाम प्रतीति विशेष्यम् इति नार्थः प्रतीतौ उल्लिख्यम् प्रतीतौ उल्लिख्यमानं प्रतीतौ उल्लिख्यमानं किं रजतं तत् प्रतीतौ विषयः भ्रान्तौ विषयः अनन्तरं बाधस्य विषयः नेदं रजतम् शुक्तिरेषा इति बाधस्य विषयः आभिप्रतीतिभिः प्रतीत्यन्तरेण च अनुपलब्धम् आसाम् विषया इति नयुज्यते कल्पयितुम् इति तत्र प्रतीतिर्वा भ्रान्तिर्वा बाधः वा एतादृशप्रतीतिभिः प्रतीत्यन्तरेण प्रत्यक्षादिप्रतीतिः प्रतीत्यन्तरेण च
अनुपलब्धः कश्चित् पदार्थः वर्तते अनिर्वचनीयः इति कथं भवता वक्तुं शक्यते? नेदं रजतम् इति बाधज्ञानम्, इदं रजतम् इति भ्रमः, प्रतीतिः इत्यनेन प्रमात्मकप्रतीतिर्वा स्वीक्रियते, कुत्रापि अथवा प्रतीतिशब्देन सामान्यतः प्रतीतिः उच्यते। रजतं हि प्रतीयते, रजतं हि भ्रान्तिविषयः, रजतं भ्रमविषयः, बाधविषयः, परन्तु कुत्रापि सततत अनुवचनीयम् इति प्रतीयते वा? केनापि प्रतीतिविशेषेण अनुपलब्धम् अनुपलब्धं रजतम् अनुपलब्धं रजतं प्रतीतेः भ्रान्तेः बाधस्य विषयः इति कथं वक्तुं शक्यते? नाम यत् उपलभ्यते, यस्यां प्रतीतौ यत् उपलभ्यते तदेव तस्य विषयः। प्रतीतौ अनुपलब्धम् अस्ति विषयः इति कथं वक्तुं शक्यते? तत्र व्याख्यानं कृतमस्ति आभिः लौकिकप्रतीतिभिः प्रतीत्यन्तरेण आगमजन्येन इति व्याख्यानान्तरं, पूर्वं प्रतीत्यन्तरेण इत्यस्य प्रमाणान्तरजन्येन इत्युक्तं, तत्र अर्थत्रयम् उक्तम्। एकः अर्थः मया उच्यते आभिः लौकिकप्रतीतिभिः प्रतीत्यन्तरेण आगमजन्येन ज्ञानेन यद्वा आभिः प्रतीतिभिः एकादिष्ठाने भूदलन अम्बुधारादि बहुत्वाभिप्रायं बहुवचनं प्रतीत्यन्तरेण इत्यस्य बाधज्ञानेन इत्यर्थः। प्रतीत्यन्तरेण इत्यस्य एकः अर्थः प्रमाणान्तरजन्यज्ञानं, द्वितीयः अर्थः आगमजन्यज्ञानं, तृतीयः अर्थः बाधज्ञानं। तत्र तेन अनुपलब्धम् आसां प्रतीतीनां विषयः इति कथं वक्तुं शक्यते इति, तत्र अनिर्वचनीयं रजतं न प्रतीयते तत् विषयः इति कथं वक्तुं शक्यते इति किल उक्तं? तत्र उपादयति शुक्त्यादिषु रजतादिप्रतीतिः वर्तते, प्रतीतिकालेऽपि तन्नास्ति इति बाह्यज्ञानं वर्तते। अयम् आशयः, यदा प्रतीयते रजतं तस्मिन् काले रजतं नास्ति इति बाधबुद्धिर्वर्तते, रजतं नास्ति इति बाधबुद्धिर्वर्तते किल, मम इदं रजतम् इति ज्ञानं भवति, इदं रजतम् इति ज्ञानं भवति, अनन्तरं बाधज्ञानं किं भवति? यस्मिन् काले यस्मिन् देशे रजतं त्वया दृष्टं तत्र रजतं नास्ति इति किल बाधबुद्धिर्भवति? इदानीं तत्र रजतम् आनीतं चेत् भवदीयं ज्ञानं भ्रमः इति कथं वक्तुं शक्यते? ज्ञायते वा? ज्ञायते वा? तदेव प्रतीतिकालेऽपि तं नास्ति इति बाधेन च अन्यस्य अन्यसाधार अयोगाच्च सदसदनिर्वचनीयम् अपूर्वमेव इदं रजतं दोषवशात् प्रतीयते इति कल्पनीयम् इति चेत् सः वदति गुरुपक्षी, शुक्त्यादिषु रजतं प्रतीयते, प्रतीतिः वर्तते, मया अन्यथा उक्तमस्ति प्रतीतिकालेऽपि तन्नास्ति इति बाधेन च। प्रतीतिकाले इत्यस्य अर्थः यदा प्रतीतिः भवति तस्मिन् समये बाधज्ञानं भवति इति मया उक्तं, स एव अर्थः युक्तः। यतः प्रतीयमान यदा प्रतीतिर्भवति तदानीं रजतं नास्ति इत्येव पश्चात् बाधज्ञानं वर्तते, तत् अनुभवसिद्धम्। अद्वैतमते एकम्, अस्माकं मते अपरम् इति तु नास्ति, मया उक्तः अर्थः समीचीनः एव। तत्र प्रतीतिकालेऽपि बाधज्ञानं, तर्हि पश्यतु शुक्तिकाले शुक्तौ रजतादिकं प्रतीयते, प्रतीयमानत्वात् असत् भिन्नम् असत् न। प्रतीतिकाले यदा प्रतीयते तस्मिन् काले वस्तुतः रजतं नासीत्,
इति बाध्यज्ञानं वर्तते बाध्यमानत्वात् सत्न बाध्यमानत्वात् सत्न सारसद्भिन्नत्वं लब्धं तर्हि इदं रजतं सारसद्भिन्नम् इदं रजतं सारसद्भिन्नम् न इदं सारसद्भिन्नं नास्ति तत् सद्रूपमेव असद्रूपमेव इति ब्रूमः चेत् तत्र वदति अन्यस्य अन्यथा भाव अयोगाच्च अन्यः पदार्थः अन्यथा न भासते शुक्तिः रजतत्वेन न भासते अन्यस्य क्यन्यथाभानं प्रतीतेय परार्थं शुक्तिः रजतत्वेन न भासते तर्हि किम् आयाति तर्हि किम् आयाति इदं बाध्यते इति कृत्वा सत्न प्रतीयते इति कृत्वा असत्न सरसदनिर्वचनीयं तत्र रजतं तु प्रतीयते रजतं तु अङ्गीकर्तव्यं भो अत्र रजतं न भासते शुक्तिरेव भासते इति ब्रूमः इति चेत् शुक्तिश्चेत् शुक्तिरिति भासेत रजतमिति कथं भासते अतः तत्र रजतम् अस्ति इति स्वीकर्तव्यं रजतम् अस्ति इति स्वीक्रियते चेत् सद्वा असद्वा सहसत्म पंक्ति अत्यंत संक्षिप्त परंतु सर्वोपि अंश आगत शुक्तियादिषु रजतादि प्रतीते इत्यनेन प्रतीयमानत्वम् उच्यते प्रतीति काले तन्नास्ति इति बाधेन इत्यनेन तत्र किं भवति तत्र सद्भिन्नत्वम् उच्यते अस्तु सहसद्भिन्नं भवतु घट एव भवतु अत्र शुक्तिरेव तत्र भासताम् चेत् अन्यस्य क्यनिथाभानं प्रतीते प्रायासं रजतमिति भाति भवता शुक्तिर्विषय इति उच्यते कथम् अतः रजतं तत्र भाति तच्च बाध्यते इति कृत्वा प्रतीयते च इति कृत्वा सहसविलक्षणम् इति स्वीकर्तव्यम् इति तद् विलक्षणम् उत्पद्यते दोषवशादिति स्वीकर्तव्यम् तत् कल्पनायामपि अन्यस्य अन्यथाभानस्य अवर्जनीयत्वात् अनिर्वचनीयं रजतं कल्प्यते चेदपि अन्यस्य अन्यथाभानं तु अवश्यं स्वीकर्तव्यमेव इति वदति कथम् इति चेत् चेदुच्यते अन्यस्य अन्यथाभानं तु अवर्जनीयम् इति अन्यथाभानं यदि न स्वीक्रियते ख्यातिः प्रवृत्तिः बाधः भ्रमत्वम् एतत् सर्वं कथं सम्भवति अन्यस्य अन्यथाभानं यदि न स्वीक्रियते अन्यथाख्यातिः यदि न स्वीक्रियते तर्हि ख्यातिः प्रवृत्तिः अत्र पश्यन्तु अयं रजतार्थी रजतार्थिनः रजतं शुक्तौ रजतमिति ज्ञानं भवति रजतमि शुक्तौ रजतमिति ख्यातिः अन्यथाभानं विना कथं भवति रजते शुक्ति रजते रजतमिति ज्ञानं तु नास्ति किल न अनिर्वचनीयरजते ज्ञानं भवति इति वक्तुं न शक्यते शुक्तौ हि रजतमिति ज्ञानं भवति न तत्र अनिर्वचने रजतम् उत्पद्यते तस्य ज्ञानं भवति इत्युक्तौ तर्हि प्रवृत्तेर्बाधा कथं वस्तुतः तत्र अनिर्वचनीयं रजतमस्ति चेत् बाधा कथं भवति शुक्रप्रकाशिकायां
इदम् उक्तमस्ति अन्यत्रैव सदा आकारेण पुरोवर्तिना विशिष्टता ज्ञानम् अनिधानम् अन्यत्र रजते सदा आकारेण अन्यत्रैव इत्युक्तम् द्रव्यत्वेन शुक्तिः भासते चेत् अनिधानम् नास्ति अन्यत्रैव सदा आकारेण रजतत्वेन आकारेण पुरोवर्तिना विशिष्टता ज्ञानम् अनिधानम् प्रतिबन्धाकारस्य पुरोवर्तिनि अभावनिश्चयस्य प्रवृत्तिबाध सचिवाद नास्ति इति प्रत्ययः प्रतिबन्धाकारः रजतत्वाकारः सः पुरोवर्तिनि शुक्तिशकले नास्ति इति कथं निश्चीयते प्रवृत्तिबाधेन प्रवृत्तिबाधः प्रवृत्तिबाधसहितात् नास्ति इति प्रत्ययः नास्ति इति नेदं रजतमित्यपि वक्तुं शक्यते प्रवृत्तेर्बाधः भवति चेत् अनन्तरम् अयं किं चिन्तयति नेदं रजतम् इति तस्य ज्ञानं भवति प्रवृत्तिबाधसहितात् नेदं रजतम् इति ज्ञानात् प्रवृत्तिबाधो नाम अन्यस्य प्रवृत्तिबाधात् अन्यस्य प्रवृत्ति स्वस्यैव अयं रजतम् तत्र उपाधत्ते तत्र स्वीकर्तुं गच्छति प्रवृत्तिस्तु बाधिता भवति तत्र न लभ्यते विसंवादिनी प्रवृत्तिर्जाता रजितुं तत्र तेन न उपात्तं स्वीकर्तुं न शक्यते भोः तर्हि इदं रजितं न एतादृशप्रवृत्तिबाधसहित रजतभेदज्ञात् किं भवति अत्र रजतत्वं नास्ति इति निश्चीयते इति अत्र ख्यातिः प्रवृत्तिः बाधः भ्रमत्वं चत्वारः विषयाः ख्यातिः नाम इदं रजतमिति ख्यातिः इदं रजतमिति ख्यातिः प्रवृत्तिः अनिसाभानमिति न भवति कुतः रजतार्थी शुक्तौ प्रवर्तते शुक्तौ कथं प्रवर्तते अनिर्वचनीयं रजतं जातमित्येव भवति शुक्तौ कुतः प्रवर्तते अनन्तरं बाधबुद्धिः कथं वक्तुं शक्यते नेदं रजतमिति बाधबुद्धिः यदि अनिर्वचनीयं रजतं तत् जायते नेदं रजतमिति बाधबुद्धिः कथम् उपवादयितुं शक्यते अनन्तरं भ्रमत्वं कथम् उपवादयितुं शक्यते तदभावति तत्प्रकारकत्वं भ्रमत्वम् तदभावति तत्प्रकारकत्वं कथं तत्र उपवादितुं शक्यते यदि अत्र वस्तुतः रजतं स्यात् इदं रजतम् इति ज्ञानं तदभावद्विशेषे तत्प्रकारकमिति कथं वक्तुं शक्यते इति अस्य अभिप्रायः तत्र प्रथमः ख्यातिः इति उक्तमस्ति प्रथमविषयः ख्यातौ कः बाधः चेत् ख्यातिप्रवृत्ति इत्यत्र रजतमिति ख्यातिः कथं भवति यदि अनिधाभावं न स्वीक्रियते शुक्तौ रजतमिति ख्यातिः कथं अनिर्वचनीयं रजतं स्वीक्रियते चेदपि शुक्तौ रजतमिति ख्यातिः भानं तु अनिधाख्याते उपवादितुं शक्यते इति तत्र वदति अनिर्वचनीयं भवता कल्प्यतां परन्तु अनिर्वचनीयम् इति प्रतीतिः नास्ति लोके परन्तु परमार्थरजतमित्येव प्रतीतिः वर्तते तत्र अद्वैति पृच्छति अनिर्वचनीयमित्यपि प्रतीतिर्नास्ति परमार्थः इत्यपि प्रतीतिर्नास्ति अद्वैति पृच्छति अनिर्वचनीयमित्यपि प्रतीतिर्नास्ति परमार्थः इत्यपि प्रतीतिर्नास्ति इति वदति अद्वैति तत्र उच्यते अनिर्वचनीयमिति प्रतीतिः नास्ति परमार्थ इति प्रतीतिस्तु अस्ति इति वयं वदामः यतः इदानीं पृच्छतु भवता किम् अपरमार्थरहितं दृष्टं वा इति कश्चित् पृच्छेत् चेत् किं वदति न परमार्थरहितमेव दृष्टम् इति वदति तर्हि यतः तादृशसंशयस्य विपर्ययस्यैव विदासः एतादृशरजतज्ञानेन भवति तेन मन्तव्यम् अस्माभिः परमार्थभूततैव रजतं ज्ञातमिति अनिर्वचनीयमित्येव प्रतीतम् इति यदि उच्यते तर्हि भ्रान्तिः बाधः प्रवृत्तिश्च न सम्भवन्ति इति कथम् इति चेत् तर्हि अनिर्वचनीयम् अनिर्वचनीयमित्येव प्रतीयते चेत् भ्रान्तिः कथं तस्य बाधा कथं कर्तुं शक्यते प्रवृत्ते
प्रवृत्ति कथम भवति यः तत्र प्रवर्तते स अनिर्वचनीयमिति ज्ञात्वा न प्रवर्तते अनिर्वचनीयमिति जानाति चेत् न प्रवर्तते एव सः आपणस्य रजित सजातीयं रजितमिति ज्ञात्वा एव प्रवर्तते भ्रान्तिबाधयोः प्रवृत्तेरपि असम्भवः अतः अन्यस्य अनिधापानग्रहे प्रतीति प्रवृत्ति बाध भ्रमत्वानाम् अनुपत्तेः तस्य अपरिहार्यत्वाच्च शुक्त्यादिरेव रचिताद्याकारेण अवभासयति इति भवता अभिवगन्तव्यम् शुक्त्यादिरेव रचिताद्याकारेण अवभासत इति भवता अभिवगन्तव्यम् स्पष्टं ज्ञायते वा अन्यस्य अन्यथा भावं नाम अद्वैतपक्षे अपि अन्यस्य नाम अनिर्वचनीयरचितस्य परमार्थरचितत्वेन भावं तेन तैः किम् उक्तम् तेन अन्यस्य अन्यथा भावेन न स्वीक्रियते स्वीकरणीयं स्वीकरणीयमिति यदि उच्यते यदि किम् उच्यते अनिर्वचनीयं रचितम् इति भवता उच्यते तद् रचितम् अनिर्वचनीयमिति भाति वा परमार्थरचितम् कथं भासते इति पृष्टम् अनिर्वचनीयमित्येव प्रतीयते इति वक्तुं न शक्यते परमार्थरचितमित्येव प्रतीयते इति वयं वदामः तेन तथा नोच्यते अनिर्वचनीयमित्येव प्रतीयते चेत् भ्रान्तिः का अनिर्वचनीयम् अनिर्वचनीयमित्येव प्रतीयते चेत् का भ्रान्तिः कथं बाधो वा तस्य बाधा किमत्र प्रवृत्तिः कथं सम्भवति अनिर्वचनीयमिति ज्ञातुं चेत् तस्य प्रवर्तते वा अनिर्वचनीयमित्युक्तः सदपि नास्ति असत् सदपि न असदपि न इत्युक्तौ न प्रवर्तते किल सात्यन्तरवादिनाञ्च सुदूरोऽपि दत्त्वा अन्यथावभासः अवश्याश्रेणीयः पङ्क्तिः भाष्यकारस्य अत्यन्तं प्रबला पङ्क्तिः या काचित् ख्यातिः आश्रीयताम् अन्यस्य अनिधाभावम् अवश्यम् अङ्गीकर्तव्यम् इति भाष्यकारः वदति कथम् इति चेत् इयं पङ्क्तिः दृश्यते चेत् स्वयम् अन्यथाख्यातिं स्वीकरोति इव भाति परन्तु तथा नास्ति इति अनन्तरं ब्रूमः ख्यात्यन्तरवादिनाञ्च सुदूरमपि गत्वा अन्यस्य अन्यथा अवभासः अवश्याश्रेणीयः कथम् असत्ख्यातिपक्षे सदात्मना असदेव भाति इति वदति बौद्धः तत्र असत् सत्त्वेन भाति तत्र असत्ख्यातिपक्षस्य उदाहरणम् एवं वक्तुं शक्नुमः माध्यमिकपक्षः अयं तत्र असत् असदित्येव भाति वा सत्त्वेन भाति वा असत् असदित्येव भासते चेत् भ्रमत्वं बाधः प्रवृत्तिश्च वक्तुं न शक्यन्ते असत् असदित्येव भासते चेत् असत् सत्त्वेन भाति असत् सत्त्वेन भाति इत्युक्तौ अनिशाभावं तु स्वीकर्तव्यम् आत्मख्यातिपक्षे अर्थात्मना योगाचारपक्षः आत्मशब्दः ज्ञानपरः तैः एवम् उच्यते ज्ञान आत्मख्यातिः बाह्यपदार्थाः न सन्ति ज्ञानमेव भाति इति तैरुच्यते ज्ञानमेव भाति इति उच्यते ज्ञानं ज्ञानमित्येव भाति वा अर्थत्वेन भाति वा ज्ञानं ज्ञानमित्येव भाति चेत् का अनुभूतिः ज्ञानम् अर्थत्वेन भाति इत्युक्ते अनिधा ख्याति भवत्येव अख्यातिपक्षः प्राभाकरसम्मतः स तु अनिधाख्यातिं सर्वथा न स्वीकरोति अन्यविशेषणम् अन्यविशेषणत्वेन ज्ञानद्वयम् एकत्वेन च विषयासद्भावपक्षेऽपि विद्यमानत्वेन इति भाष्यपङ्क्तिः तथा वदति अन्यविशेषणम् अन्यविशेषणत्वेन कथम् इति चेत् तैः इदं रजतम् इति एकं ज्ञानं न स्वीक्रियते इदमिति पुरोवृत्तिविषयकं प्रत्यक्षात्मकं ज्ञानम् रजतमिति स्मरणम्
तदानीम् इति उच्यते अन्यविशेषणम् अन्यविशेषणम् रजतत्वं रजतस्य विशेषणं तत् इदमर्थ विशेषणत्वेन भाति अतः तत्रापि अनिधाख्यातिः अस्ति इति उच्यते इदं रजतम् इत्यत्र रजतत्वं कस्य विशेषणं रजतस्य वस्तुतः रजतस्य विशेषणं स्मरणं तु परमार्थरजतविषयकं तत्र आपणस्य रजतविषयकं स्मरणं तत्र रजतत्वं कुत्र विशेषणम् इदमर्थे रजतत्वं तावत् वस्तुतः रजते विशेषणं तत् इदमर्थविशेषणत्वेन भाति इति भाष्यकथा उक्तम् परन्तु तेषां मते तथा नोच्यते किल तैः ज्ञानद्वयम् उच्यते ज्ञानद्वयम् उच्यते स्मृतौ विशेषणतया भातम् स्मृतिविशेषणं वा स्मृतौ विशेषणतया भातं रजतत्वम् इदमत्सु विशेषणतया भाति इति तत्र टीकाचार्यैः उच्यते सम्मतम् एवं नास्ति भाष्यकृता कथमेवम् उच्यते इति चेत् आपादनं भाष्यकारेण क्रियते सम्मतं तथा नास्त्येव भाष्यकारेण उच्यते तत् रजतत्वम् अन्यविशेषणत्वेन भाति इति भवता अङ्गीकर्तव्यम् इति उच्यते ज्ञानद्वयम् एकत्वेन भाति इदं रजतमिति ज्ञानद्वयम् वदति एकं ज्ञानम् इत्येव अनुभवः वर्तते जनाः एवं प्रतीयन्ति वा मम ज्ञानद्वयम् इदं रजतम् इति ज्ञातम् ज्ञानद्वयम् एकत्वेन ज्ञातम् विषयासद्भावपक्षेऽपि विद्यमानत्वेन विषयः नास्ति इति अन्यन्मतम् निर्विषयख्यातिः इति वदन्ति निर्विषयख्यातिः इदं तावत् प्राधान्यमतं नास्ति निर्विषयख्यातिः तत्र माध्यमिकानामेव एकः पक्षः तत्र विषय असद्भावपक्षे विद्यमानत्वेन भाति अविद्यमानः विषयः विद्यमानत्वेन भाति अविद्यमानः अविद्यमानत्वेन भाति चेत् अनिधा तत्र ग्रहत्वं प्रवृत्तिः बाधश्च उपादयितुं न शक्यन्ते इति स्थितिः तत्र असत्ख्यातिः निर्विषयख्यातिः इत्युभयोः भेदः वर्तते एकस्मिन् पक्षे दृष्टान्तः वर्तते गन्धर्वनगरादिकम् गन्धर्वनगरादिकम् दृष्टान्तः कस्यचित् पुरुषस्य गन्धर्वनगरादिकं मया दृश्यते इति अनुभवः वर्तते उपरि गन्धर्वनगरादिकम् इति दृष्टान्त अस्ति वा टीकायां तत्र एवमस्ति तत्र गन्धर्वनगरादिकं विषयः नास्ति नास्त्येव तादृशं विषयः नास्त्येव तत्र सः विद्यमानत्वेन भाति निर्विषये ख्यातिः पूर्वम् असत्ख्यातिः इत्युक्तं किल असत्ख्यातिः निरधिष्ठानख्यातिः अथवा निर्विषये ख्यातिः निरधिष्ठानख्यातिर्व असत्ख्यातिर्नाम असदेव ख्यायते इति अयम् आशयः तत्र तिमिरदोषग्रस्तस्य पुरुषस्य केशस्तवक ज्ञानं भवति तिमिरदोषेण आक्रान्तं चक्षुः पुरतः केशस्तवकः वर्तते इति ज्ञानं भवति केशस्तवकः सर्वथा अविद्यमानः नास्ति केशस्तवकः यत्र कुत्रापि अस्ति केशस्तवके एकदन्त्वेन ज्ञानं भवति केशस्तवकः सर्वथा अविद्यमानपदार्थाः न गन्धर्वनगरादिवत् ज्ञायते वा
कैटराक्ट चक्षुषा पुरतः केशस्तबक दृश्येत अयम केशस्तबक केशस्तबक अत्र नास्ति यत्र कुत्रापि अस्ति अत्र इदं तेन प्रतीतिर्भवति भवति अनिसाख्यातिरेव इति वदन्ति भाष्यकाराः किञ्च अनिर्वचनीयम् अपूर्वरचितम् अत्र जातमिति वदतः तस्य जन्मकारणं वक्तव्यम् अनिर्वचनीयम् अपूर्वरचितं जातमिति भवता उच्यते केन जन्यते अनिर्वचनीयम् अपूर्वरचितम् इति चेत् यथा तत्प्रतीतिः तस्याः तद्विषयत्वेन ऋतुत्वे प्राक् आत्मलाभायोग प्रतीतिः रजतविषयकं प्रतीतिरेव रजतजनिका इति वक्तुं न शक्यते प्रतीतिः रजत अवगाहिनी रजतोत्पत्तेः प्राक् रजतप्रतीतिः कथं भवति प्रत्यक्षात्मिका प्रतीतिः किल तत्र उच्यते प्रथमतः रजतप्रतीतिः विषयरहिता जायते अनन्तरं रजतम् उत्पादयति अनन्तरं रजतविषयिणी भवति इति वदामः इति चेत् एवं महताविधम् उपवादनं तत् कथं भवति ज्ञानस्य निर्विषयकत्वं कथं वक्तुं शक्यते निर्विषयकमपि ज्ञानम् यदि भवति तर्हि पुनः तस्य रजतविषयकत्वं किमर्थं वक्तव्यम् अनन्तरं तावत्पर्यन्तं ज्ञानं न भवत्येव प्रथमतः ज्ञानं जायते निर्विषयकं जायते रजतम् उत्पादयति अनन्तरं रजतविषयकं भवति इत्युक्तौ तावत्पर्यन्तं ज्ञानं तु न तिष्ठति अत एव महतामिदम् उपवादनम् इत्युक्तम् अथ इन्द्रियादिगतो दोषः इन्द्रियादिगतः यः दोषः वर्तते स एव जन्मकारणम् अनिर्वचनीयरचितस्य जन्मकारणमिति वक्तव्यम् सः दोषः पुरुषगतः कथम् तत्र अर्थगतकार्यं शुक्तिगतकार्यम् अनिर्वचनीयम् रजतम् उत्पादयेत् इन्द्रियाणि उत्पादकानि इत्युक्तम् इन्द्रियाणि ज्ञानोत्पादकानि न तु अनिर्वचनीयरजत उत्पादकानि तदुपरि पृष्टम् दुष्टानि इन्द्रियाणि दुष्टानि इत्यस्य दोषसहितानि इन्द्रियाणि दोषसहितानि इन्द्रियाणि इत्यर्थः दोषसहितानि इन्द्रियाणि अनिर्वचनीयं रजतं जनयन्ति इति ब्रूमः इति चेत् तेषामपि स्वकार्यभूते ज्ञाने एव हि विशेषकरत्वम् तत्र दुष्टानि इन्द्रियाणि किं कुर्यात् किं कुर्युः दुष्टानि इन्द्रियाणि स्वकार्ये ज्ञाने विशेषं कुर्युः विशेषम् आदध्युः परन्तु तानि दुष्टानि इन्द्रियाणि तत्र अर्थगतकार्यविशेषं न जनयेयुः अर्थगतकार्यविशेषं न जनयेयुः नापि दुष्टानि इन्द्रियाणि दुष्टानि इन्द्रियाणि दुष्टानि इन्द्रियाणि अनिर्वचनीयरजतस्य कारणानि इति वक्तुं न शक्यते दुष्टानि इन्द्रियाणि ज्ञाने विशेषं कुर्युः कः विशेषः ज्ञाने भ्रान्तित्वं जनयेयुः परन्तु भवता विषये किल विशेषः उच्यते अनिर्वचनीयं रचितं जायते शुक्तौ अनिर्वचनीयं रचितं जायते इति तत्र विषये विशेषः उच्यते तत् कथं सम्भवति नापि दुष्टानि इन्द्रियाणि तेषामपि स्वकार्यभूते ज्ञाने एव हि विशेषकरत्वम् पूर्वमेव इन्द्रियगतदोषः इति स्वीकृत्य तन्न इति उक्तं किल एवम् अत्र दुष्टानि इन्द्रियाणि इत्यनेन तस्य को भेदः इन्द्रियगतदोषः यदा विषये किमपि न करोति चेत् दुष्टानि इन्द्रियाणि अपि न कुर्वन्ति अत्र टीकायाम् उक्तम् दुष्टपुरुषसन्निधानात् यथा देशादिषु दोषाः प्रादुष्युः
दुष्टपुरुष सन्निधानात् तत्र ग्रामे दोषः भवति तद् दुष्ट इन्द्रिय सन्निधानात् विषये कार्यविशेषः भवति इत्युक्तम् तत्र का अनुभूतिः भवताम् इन्द्रियगतो दोषः इत्युक्तं किल तद् इन्द्रियस्य कारणत्वं नोक्तम् इन्द्रियगतः दोषः अर्थगतकार्यं प्रति जनकः भवतु इति पृष्टम् अर्थगतकार्यं प्रति इन्द्रियगतदोषः कथं कारणं भवति इति समाधानमुक्तम् नापि इन्द्रियाणि इन्द्रियाणि इति मध्ये आगतम् दुष्टानि इन्द्रियाणि इत्यनेन तेषामपि दुष्टानापि इन्द्रियाणां स्वकार्यभूते ज्ञान एव हि विशेषकरत्वम् ज्ञान एव विशेषकराणि भवन्ति इन्द्रियाणि इति अभिप्रायः अनादि मिथ्याज्ञान उपादानत्वं तु पूर्वमेव निरस्तम् अनादि मिथ्याज्ञानेन अनिर्वचनीयं वचितुं जायते इति पूर्वमेव निरस्तम् इति पूर्वं कुत्र निरस्तम् इति चेत् अनादि मिथ्याज्ञानेन अनिर्वचनीयं वचितुं जायते इति रविलक्षणत्वाधिकरणन्याय अत्र प्रवर्तते आश्रयानुपत्यादयः अत्र ग्राह्यः इत्युक्तम् भाष्ये अनादिमिथ्याज्ञान उपादानत्वं तु पूर्वमेव निरस्तम् इत्युक्तौ न विलक्षणत्वाधिकरणन्यायः अत्र न प्रसरति इत्युक्तम् तत्र अज्ञानस्य मिथ्यात्वेन वक्तुं न शक्यते इति अभिप्रायः किञ्च अपूर्वम् अनिर्वचनीयम् इदं वस्तुजातम् रजतादिबुद्धिशब्दाभ्याम् कथमेव विषयीक्रियते न घटादिबुद्धिशब्दाभ्याम् तत्र पृच्छति इदम् अपूर्वम् अनिर्वचनीयम् इत्युक्तम् अपूर्वम् नाम प्रसिद्धरजतभिन्नम् प्रसिद्धरजतभिन्नम् इति भवता उच्यते तर्हि रजतशब्दः एव तत्र भवति रजतबुद्धिरेव तत्र भवति इति कुतः इदं तु वास्तविकरजतम् नास्ति अतः रजतशब्दः वा रजतबुद्धिर्वा अत्र न प्रवर्तेत किं प्रवर्तेत घटबुद्धिर्वा घटशब्दो वा तथा नास्ति रजतशब्दः रजतबुद्धिश्च यथा प्रवर्तेते तद्वत् घटादिबुद्धिः घटादिशब्दश्च प्रवर्तेत अविशेषात् इदं तु प्रसिद्धरजतं तु न इति चेत् रजतसादृश्यम् अस्ति चेत् तर्हि रजतसदृशौ इति रजतसदृशम् इति प्रतीति स्यात् तथैव व्यवहारश्च स्यात् न रजतत्वम् इति कश्चित् जातिः जातिविशेषः रजतत्वजातियोगः प्रसिद्धरजतेऽप्यस्ति प्रसिद्धरजतेऽप्यस्ति अनिर्वचनरजते रजतेऽप्यस्ति अतः रजतशब्द रजतशब्दबुद्धिः तत्र भवतः घटादिशब्दबुद्ध्योः तत्र प्रसङ्गः नास्ति चेत् तर्हि रजतत्वजातिः परमार्थभूता वा अपरमार्थभूता वा परमार्थभूता इति वक्तुं न शक्यते तस्य अपरमार्थान्वययोग जातिः इति परमार्थः भवति तर्हि अपरमार्थे वस्तुनि जाते अन्वया न स्यात् अपरमार्थभूता जातिः इत्युक्तौ परमार्थ अन्वया न भवति जातिः अपरमार्थभूता इति चेत् परमार्थे कथं जातिर्भवति अपरमार्थे परमार्थबुद्धिशब्दयोः निर्वाहकत्वयोगाच्च अपरमार्थे जातौ परमार्थविषयकबुद्धिर्वा परमार्थविषयकव्यवहारो वा निर्वाहयितुं न शक्यते इति वदति जातिः परमार्थभूता इत्युक्तौ तस्य अपरमार्थे व्यक्तौ कथं स्थितिः न जातिः अपरमार्था इत्युक्तौ सत्यर्जते कथं स्थितिः सत्यर्जते कथं स्थितिः तदेव जातिः परमार्थभूता वा अपरमार्थभूता वा परमार्थभूता इत्युक्तौ अपरमार्थे अन्वयः न भवति सत्यजिते तु कः स्वामिपरमार्थः जातिः परमार्थः एव अपरमार्थः चेत् अनन्तरं नापि अपरमार्थभूता इति द्वितीयपक्षः जाति अपरमार्थभूता इत्युक्तौ परमार्थे अन्वयः न भवति परमार्थभूते अर्थे अपरमार्थभूता जातिः न भवति अपरमार्थे परमार्थबुद्धिशब्दयोः निर्वाहकत्वयोगाच्च अनन्तरम् अपरमार्थे परमार्थबुद्धिर्वा परमार्थशब्दो वा परमार्थबुद्धिर्नाम परमार्थत्वेन बुद्धिः परमार्थत्वेन व्यवहारः तत्र न भवति इत्युच्यते